भगवति हरिवल्लभे मनोज्ञे त्रिभुवनभूतिकरी प्रसीद मह्यम्। नमो नमः सारस्वतसेविनः संस्कृतानुरागिणः मम मित्राणि। अहं साधना शर्मा संस्कृतसाप्ताहिकी कार्यक्रमस्य अस्य उद्घोषिका भवतां सर्वेषां स्वागतं करोमि। अद्य शरद पूर्णिमा पर्वणः भवतां समेषां कृते शुभकामनाः। भो मित्राणि, वयं प्रतिदिनं जीवने दानं कुर्मः। तत्र महादानं किं भवति? मम सहयोगिना नरेन्द्र दत्त सेमवालेन प्रस्तूयते सुभाषितम्। शृणुमस्तावत्। अन्नदानात् परं दानम् न भूतो न भविष्यति। अन्नेन धार्यते सर्वम् जगत् एतच्चराचरम्। अन्नदान महादान है, जिससे बड़ा दान न कभी हुआ है और न कभी होगा, क्योंकि भोजन इस संसार की सबसे बड़ी जरूरत है। आकर्णितं सुभाषितम्। अन्नम् इज लाइफलाइन उक्तम्। चरे अचरे वा वर्तमानस्य ब्रह्मणः लक्षणं प्रसंगांशे श्रावयति श्रीमद्भागवतः प्रथमं श्लोकम् अस्माकं सहयोगी रूपलाल शर्मा। जन्माद्यस्य यतोऽन्वयादितरतश्च चार्थेष्वभिज्ञस्वरान् तेने ब्रह्म हृदय आदिकवये मुह्यन्ति यत् सूरयः तेजो वारिमृदाम् यथा विनिमयो यत्र त्रिसर्गो मृषा धाम्ना स्वेन सदा निरस्तकुहकम् सत्यं परं धीमहि सत्यं परं धीमहि। धर्मः प्रोज्झित कैतवोऽत्र परमो निर्मत्सराणां सताम् वेद्यं वास्तवमत्र वस्तु शिवदम् तापत्रयोन्मूलनम्। श्रीमद्भागवते महामुनिकृते किं वा परैरीश्वरः सद्यो हृद्यवरुध्यतेऽत्र कृतिभिः शुश्रूषुभे तत्क्षणात् शुश्रूषुभे तत्क्षणात्। जगतः व्याप्तस्य ब्रह्मणः लक्षणं श्रुतम्। इदानीं जगतः साप्ताहिकीं वार्तां श्रावयति डॉक्टर सुषमा कुमारी, अस्माकं सहयोगिनी। प्रधानमन्त्रिणा नरेन्द्र मोदिना भारतदेशस्य विकासाय सम्पूर्ण भारतवासिनः समग्र अवलोकनाय समाहूताः। विदेशमन्त्रिणा डॉक्टर एस जयशंकरेण ऑकलैंड नगरे मोदी एट 20 ड्रीम्स मीट डिलीवरी इति नामधेयस्य पुस्तकस्यास्य विमोचनं विहितम्। लोकसभाध्यक्षेण ओम बिड़ला वर्येण जकार्तायां G20 देशानां संसत् पदासीनाधिकारिणः सम्बोधिताः। उत्तरकाश्यां पर्वतशिखरे अवरुद्धानां पर्वतारोहिणाम् अन्वीक्षणाभियानं
सम्प्रवर्तते। तत्र साम्प्रतं यावत् 16 शवाः निष्कासिताः। प्रधानमन्त्रिणा नरेन्द्र मोदिना एकं जनपदम् एकम् उत्पादं योजनामेतां संवर्धयितुं जनपदाः समाहूताः। केन्द्रीय गृहमन्त्री अमितशाहः पूर्वोत्तर राज्यानां 3 दिवसीय यात्रारतो वर्तते। निर्वाचन आयोगः मतदातॄणां कृते वर्षात्मकं सम्प्रवर्तमानः कार्यक्रमः एकः प्रारब्धः। प्रधानमन्त्री नरेन्द्र मोदी आकाशवाणीतः मन की बात इति कार्यक्रमे अक्टोबर 30 तारिकायां जनान् सम्बोधयिष्यति। साप्ताहिकी वार्ता श्रुता अस्माभिः। अद्य अस्माभिः सह संवादाय समुपस्थितोऽस्ति संस्कृत जगति संस्कृत सेवा परकैः नैकैः पुरस्कारैः सम्मानैश्च सभाजितः ज्योतिष कर्मकाण्ड दक्षः वैदिक संस्कृत विद्वान् व्याकरण साहित्य दर्शनाचार्यः आचार्यः प्रोफेसर मोहन लाल शर्मा अस्ति आकाशवाण्याम् अस्माकम् अतिथिः अद्य। आचार्य आकाशवाण्याः एतस्मिन् संवाद प्रभागे भवतां हार्दिकं स्वागतम्। देवेन्द्रमौलिमन्दारः मकरन्दकणारुणाः विगनं हरन्तु श्रीराधा कृष्णपादाब्जरेणवः। आकाशवाण्याः स्वागतानन्तरं भवद्भिः स्वागतेन अहं धन्योऽस्मि यत् संस्कृतसेवाः करणाय अहम् उपस्थितोऽस्मि। संस्कृतं संस्कृतिश्चैव श्रेयसे समुपास्यताम्। आचार्य सर्वप्रथमः प्रश्नः यत् भारतीय संस्कृत्यां 16 संस्काराणां का आवश्यकता इति विषये ज्ञानप्रकाशः भवत्श्रीमुखेन। जातस्य हि ध्रुवो मृत्यु ध्रुवं जन्म मृतस्य च इति गीतायां भगवता कृष्णेन कथितम्। अर्थात् ये जीवाः जन्मं गृह्णन्ति ते मृत्युमपि प्राप्नुवन्ति। अतः गुणधर्म सिद्धान्त एव भारतीया संस्कृतिः। भारतीय संस्कृत्याः ये शास्त्राणि सन्ति ते कथयन्ति यत् चतुर्लक्ष परिमित योनयः सन्ति तत्र भगवत् कृपया एव तथा स्वपुण्यपुञ्जेन एव मनुष्य योनिं प्राप्नोति। मनुष्य शरीरं प्राप्तं कृत्वा जीवन पर्यन्तं स्वकीय सद् असद् कर्माणां पुण्यपापं सुखं दुःखं आदि जन्मतः एव भोगं प्राप्नोति। अवश्यमेव भोक्तव्यं कृतं कर्म शुभाशुभम् इति भगवता कृष्णेन गीतायां कथितं। शुभ अशुभ कर्मानुसारं विभिन्न योनिनां जन्मः भवति। यत् वैदिकैः कर्मभिः पुण्यैः निशिकादिर्द्विजन्मनां कार्यः शरीर संस्कारः पावनः प्रेत्य चेह च इति भगवता मनुना कथितम्। अतः संस्काराणाम् आवश्यकता वर्तते। आचार्य साधु उक्तं सम्प्रति श्रोतुमिच्छामः यत् संस्काराणां किं प्रयोजनं, संस्कार शब्दस्य का व्युत्पत्तिः एवं संस्काराणां कति संख्या। संस्काराः सामान्यतः प्रकारद्वयेन वर्तते। एकं वर्तते दोषापनयनाय, अपरा च गुणाधानाय। क्वचित् विद्वांसः तिस्रभेदा अपि कथिता यत् प्रथमं दोषमार्जनाय, द्वितीयम् अर्थसंयाधानाय, तृतीयं हीनाङ्गपूर्तये। चूडाकरण संस्कारः, उपनयन संस्कारः, वेदारंभ संस्कारः, ब्रह्मव्रत संस्कारः, वेदव्रत संस्कारः, गोदान संस्कारः, समावर्तन संस्कारः, विवाह संस्कारः, बाह्यव्रत संस्कारः, अंतकर्म संस्कारः। इत्थमेव 16 संस्काराः कथिताः। एवं महर्षि अंगिरा द्वारा गर्भाधानादि 16 संस्काराणां कथनं कृत्वा तेन स आग्रायण अष्टकाः श्रावणी कर्म, आसुयुजी कर्म, प्रत्यवरोहण कर्म, दर्श श्राद्ध कर्म, वेदारंभ कर्म, वेदोत्सर्जन कर्म एवं प्रतिदिन संपन्न भूतानां पंच महायज्ञानाम् इत्थं सम्मिल्य 25 संस्काराः तैः स्वीकृता।
40 क्वचित् 25 क्वचित् 16 संस्काराणां प्रकारं कथ्यते। जातकर्ण ऋषि द्वारा बाह्य संस्काराणां संख्या 16 कथिता। गर्भाधान संस्कारः, पुंसवन संस्कारः, सीमन्तोन्नयन संस्कारः, जातकर्म संस्कारः, नामकरण संस्कारः, अन्नप्राशन संस्कारः, चूड़ाकरण संस्कारः, उपनयन संस्कारः, वेदारंभ संस्कारः, ब्रह्मव्रत संस्कारः, वेदव्रत संस्कारः, गोदान संस्कारः, समावर्तन संस्कारः, विवाह संस्कारः, बाह्यव्रत संस्कारः, अंतकर्म संस्कारः संपन्नं करणीयम्। आचार्य संवाद प्रभागस्य अन्तिमे चरणे प्रश्नः यत् साम्प्रतिके समये कर्मकाण्डस्य किं वैज्ञानिकं महत्त्वं, केन प्रकारेण च सम्प्रति कर्मकाण्डे शैथिल्यं समधिगतम्, एवं च साम्प्रतं किं करणीयं येन मानवजीवनं सफलं भूयात्। उभाभ्यामेव पक्षाभ्यां खे यथा पक्षिणां गतिः तथैव ज्ञानकर्मभ्यां प्राप्यते शाश्वती गतिः। कुमारिलभट्टेन कथितम्। एवं यजुर्वेदस्य 40 अध्यायेऽपि कुर्वन्नेवेह कर्माणि जीजीविच्छेषता समः। ये खलु मानवशरीरं नेक पूर्व वैभव समर्जित पुण्य पुंज परिपाकवशात् प्राप्यते इति विदितं वर्तते। अतः शरीरेणैव मुक्तिपदं प्राप्तुं शक्नोति मानव इत्यपि मनुष्ययोनिरेव इयमेका भवसागरं तर्तुं कामानां मूर्तिमती नौका इति आनन्देन सर्वे मन्यन्ते। मानवशरीरधारिणा खलु जन्ममात्राद् एव चरण एकः प्रक्षिप्त एव वर्तते अस्यां नौकायां। केवलं द्वितीयं चरणम् उत्थाप्य स्थानस्य एव अवकाशोऽधुना अर्थात् स्वल्प परिश्रमस्यैव आवश्यकता वर्तते इदानीम् इति। अतएव मानवशरीरस्य शरीरान्तरेभ्यः श्रेष्ठता सम्मानितास्ति सर्वैरपि पंडितप्रवरैः अनुभवपारंगतैः तत्त्वदर्शिभिः एवं कथितम्। अंतःकरण शुद्धि मंत्रेण किल जीवो न मुक्तिपदं प्राप्तुं प्रभवति साधरिते उपासनया असुलभा इति सर्वतो निर्विवादं मन्यन्ते। आचार्य 16 संस्कार कर्मकाण्डादि विषये भवतां सदुपदेशेन ज्ञान प्रवाह माध्यमेन च अनुगृहीताः वयम्। एतस्मै संवादाय भवद्भ्यः पौनः पुण्येन हार्दाः धन्यवादाः। सादरमागतानां श्री संस्कृति संस्कृतपभूषकानाम् उपस्थितानां श्रोत्रीवराणां तान्मोहनो नमति सादरभावदृष्ट्याः। धन्यवादः। जयतु भारतं, जयतु संस्कृतम्। अस्माभिः साक्षात्कारः श्रुतः, ज्ञाताश्च संस्कार कर्मकाण्ड विषयेण सम्बद्धाः अनेके विषयाः। सम्प्रति संस्कृते गतिविधीनां ज्ञानाय सरामः दिग्दर्शनांशे। दिग्दर्शनांशं प्रस्तौति अस्माकं सहयोगी पुरुषोत्तम शर्मा। दिल्लीस्थेन केन्द्रीय संस्कृत विश्वविद्यालयेन छात्रहित साधनाय प्रतिस्पन्दनम् इत्याख्यं मोबाइल ऐप इति चरिष्णुतन्त्रमेकं विनिर्मितम्। अनेन चरिष्णुतन्त्रेण छात्राः तेषां समस्याः काठिन्यं च अधिकारिभ्यः सूचयित्वा समाधानं प्राप्स्यन्ति। काशी विद्वत् परिषदा सद्य एव एकं महत्वपूर्णम् उपवेशनम् आयोजितम्। अस्मिन् उपवेशने पद्मभूषणः प्रोफेसर वसिष्ठ त्रिपाठी सर्वसम्मत्या परिषदः अध्यक्षः चितः। अवधेयं यत् प्रोफेसर रामयत्न शुक्लस्य निधनात् अध्यक्षपदं रिक्तमासीत्। दिल्लीस्थे श्री लाल बहादुर शास्त्री केन्द्रीय संस्कृत विश्वविद्यालये अस्य मासस्य 18-19 च दिने राष्ट्रिया संगोष्ठी आयोजनं
योजयिष्यते। अस्यां संगोष्ठ्यां राष्ट्रियशिक्षानीतेः क्रियान्वयने समस्याः समाधानं चीति विषये परिचर्चा भविष्यति। तत्र प्रतिष्ठिताः शिक्षावेत्तारः प्रतिभागं करिष्यन्ति। राजधान्यां नवदिल्ल्यां विजयदशमी पर्वणि श्रीलालबहादुर शास्त्री केन्द्रीय संस्कृत विश्वविद्यालये स्थापना दिवसस्य हीरक महोत्सवस्य शुभारम्भः अभवत्। अत्रावसरे कुलपतिः प्रोफेसर मुरली मनोहर पाठकः घटस्थापनम् अकरोत्। कार्यक्रमे आचार्याः अन्ये च कर्मचारिणः उपस्थिताः अवर्तन्त। एवं वार्ताः सततं विलसन्तु जगति। बालानां प्रभागे प्रस्तूयते इदानीम् एका कविता। भो बालाः, वयं प्रतिदिनं किं किं कुर्मः एतस्मिन् विषये कविता प्रस्तूयते इदानीम्। प्रातः काले स्मरणीयम् दन्तधावनं करणीयम् सम्यक् स्नानं करणीयम् देवस्मरणं करणीयम् विद्याभवनं गमनीयम् तत्र पठनं करणीयम् सायं नाट्यं नटनीयम् रात्रौ शयनं करणीयम् प्रातः काले स्मरणीयम्। इदानीं समयः एक भारत श्रेष्ठ भारत इत्यस्य। उक्तम् उड़िया भाषायां मातृभूमि मातृभाषारर ममता या हृदये जानमे नाहे ताको यदि ज्ञानी गणरे गणिवा अज्ञानी रहिवे काहे। एक भारत श्रेष्ठ भारत अंशे पंचवाक्यानि प्रस्तौति मुदिता वेतालः संस्कृत हिंदी उड़िया भाषायाम्। प्रथमं वाक्यमस्ति अधुना कः मासः चलति। पहला वाक्य है आजकल कौन सा माह है। उड़िया में आजिकाली केउ मास चालीछि। द्वितीयं वाक्यमस्ति अधुना आश्विन मासः प्रचलति। दूसरा वाक्य है आजकल आश्विन का महीना चल रहा है। उड़िया में आजिकाली आशीवन मास चालीछि। तृतीयं वाक्यमस्ति आश्विन मासे किम पर्व परिपाल्यते। तीसरा वाक्य है आश्विन मास में कौन सा पर्व मनाया जाता है। उड़िया में आशीवन मासरे केउ पर्व पालन हुए। चतुर्थम वाक्यमस्ति आश्विन मासे विजयादशमी पर्व परिपाल्यते। चौथा वाक्य है आश्विन मास में विजयादशमी पर्व मनाया जाता है। उड़िया में आशीवन मासरे विजयादशमी पालन हुए। पंचमं वाक्यमस्ति विजयादशमी पर्व असत्ये सत्यस्य प्रतीक स्वरूपमस्ति। पांचवा वाक्य है विजयादशमी पर्व असत्य पर सत्य की विजय का प्रतीक है। उड़िया में विजयादशमी असत्य उपरे सत्यर विजयर प्रतीक अटे। धन्यवादाः। अस्मिन् सप्ताहे आश्विन मासः वर्तते। पुनः विजयदशमी पर्व अपि आसीत्। तस्य एव विषये अस्माभिः पञ्चवाक्यानि श्रुतानि। भारतस्य ऐतिह्यं ज्ञातुम् इदानीं सरामः अन्वीक्षकी प्रभागे। अक्टोबर मासस्य 3 दिनाङ्के दलाई लामा नोबेल शान्ति पुरस्कारेण पुरस्कृतः। अस्मिन् दिवसे शारदीय अष्टमी पर्व आसीत्। अक्टोबर मासस्य 4 दिनाङ्के शारदीय नवमी पर्व आसीत्। पुनः अस्मिन्नेव दिने रामचन्द्र शुक्लस्य जन्म अभूत्। अक्टोबर मासस्य 5 दिनाङ्के विजयदशमी पर्व आसीत्। अस्मिन् दिने रानी दुर्गावत्याः जन्म अपि अभवत्। 6 दिनाङ्के भारतीय खगोलशास्त्रिणः मेघनाद साहा महोदयस्य जन्म अभूत्। 7 दिनाङ्के गुरु गोविन्द सिंहस्य निधनं जातम्। 8 दिनाङ्के वायुसेना दिवसः आसीत्। 9 च दिनाङ्के शरद पूर्णिमा पर्व अस्ति। हो सुहृद्वर्याः, इदानीं समागता अस्ति अवसानवेला। अयि सुहृद्वर्याः, प्रियाः श्रोतारः, भवन्तः कार्यक्रमस्य सम्बद्धान् अनुभवान् अस्मभ्यम् ईमेल माध्यमेन प्रेषयितुम् अर्हन्ति। अस्माकम् ईमेल सङ्केतः वर्तते sanskrittahike@gmail.com। आगामिनि सप्ताहे अस्मिन्नेव समये नूतनम् अङ्कम् आदाय पुनः उपस्थापयिष्यामः। तावत् पर्यन्तं सर्वेभ्यः सादरम् अभिवादनम्। शुभं मङ्गलम्।